महेद्योः प्रदेवेजन इमं यज्ञं मे मिक्षरामि प्रदान्नो भरे एमभे ओषादय संवदन्ते मे दहराज्ञा यस्मै कृणोनि ब्राह्मणस्तं राजन्वारयामसे आकलशे जुधापरि पवित्रे परेशिच्यरे उक्थैर्यज्ञे च वर्धते। इवं मे गङ्गे वनेतरत्परिचरद्रिस्तामं सचरापरुष्ण्या अचिज्ञामारद्भृतविरत्तयार्जे एके शृणुह्यादुषमाया काण्डात् प्ररोहन्ति पुरोजपरे इवानो दोर्वे प्रदानसहस्रेण च अश्वत्थेव निषदानं वर्णेव दरिष्कृता गोभाजिक्किला आसरयत्सनवरवरोजम् याः फलिनीर्या आबला आपुष्पायाश्च पुष्पिणीः बृहत्तरिप्रसूदास्तानो मुञ्चन्तं हासः सहिरत्नानि दाशुषे सुवारीदविराभगाः सम्भागं चित्रमीमहे हिरण्यरोमस्य हिरण्यसुन्द्रगवानवात्सैर्हिरण्यवर्णः हिरण्ययात्तर्योनेर्निषद्या हिरण्यदारार्त्यन्नामस्मै इवास्वासाः परिवीरागात्सौ श्रेयान् भवति जायमानः कवय उन्नायन्ति स्वाध्यो देवयन्ताः पूर्णादरविपरा आपरतपूर्णापदरापदापस्ने विक्रेणावः इशमोर्जं जरक्रतो तत्त्वायामी शुनश्येवावृणश्रेष्ठव कलशद्वयोर्मध्ये वरुणावाहने विनियोगः। ॐ दत्तायामि ब्रह्मणा वन्दमानस्तराजास्तेजामानाभिर्भिः हेलमानावरुणेह बौद्धरोजं नमान आय प्रमाजी कलशद्वयोर्मध्ये सङ्गं सपरिवारं सायुर्हृत्तिकं वरुणमावाहयामि भूः वरुणमावाहयामि भुववरुणमावाहयामि स्ववरुणमावाहयामि भूर्भुवत्वा वरुणमावाहयामि स्थापयामि पूजयामि आवाहिरवरुणमूर्तये नमः। विलेपनार्थे गन्धं समर्पयामि, अलङ्करणार्थे अक्षरान् समर्पयामि, पूजार्थे पुष्पाणि समर्पयामि, धूपदीपार्थे अक्षरान् समर्पयामि, नैवेद्यार्थे भारत्वत्तिराबालां वन्दिवेदयामि। वरुणमूर्तये नमः। सत्यं व्रतेर्वृथिञ्जामि अमृतं भवरमृतावस्तरणमसि स्वाहा। धेनमुद्रां प्रदर्श्य ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। मध्ये व्राजनार्थे पानीयं समर्पयामि। ॐ प्राणाय स्वाहा अमृतपानीयं समर्पयामि। अमृताभिधानमसि नैवेद्यमुद्वासयामि। उत्तराभोजनं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करार्दनार्थे चन्दनं समर्पयामि। मुखवासार्थे पूगे फलदाम्बूलं समर्पयामि। सुवर्णपुष्पदक्षिणां समर्पयामि। ॐ दत्त्वा आयामि ब्रह्मणा वन्दमानस्तराजास्तेजामानाभिर्भिः हेलमानावरुणेह बौद्धरोजं नमान आय प्रमाशी वरुणमूर्तये नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। अनेन कृतभोजनेन तेन श्रीवरुणप्रीयताम्। ॐ तत्सत्। करबण्डपध्यानं करिष्ये। ओमुत्तत्तो जनकाञ्चनेन रुचिरं तुङ्गाङ्गरङ्गस्थलं मध्यस्फाटिकवित्तिकावरदरे स्तम्भैश्चैमैः शिवैः द्वारैश्चामररत्तराजगजरे शोभामण्डितैः रत्रायन्नैर्वशङ्कपद्मरपरैः प्रभ्राजरन्वृत्तिकैः मुक्ताजालविलम्ब्यमण्डपैरैर्वज्रैश्चराबाणकैः नानारत्नवज्रपदैत्यकलशेरं चन्द्रशोभावहं माणिक्योज्ज्वलदीपदीप्तरचरं लक्ष्मीविलासात्वरं ध्यायेन्मण्डपमर्चने सकलं वेपं विरैः सारगायिर्मण्डपध्यानं समर्पयामि। अथा पीठपूजाख्यं कर्म करिष्ये। ॐ गुं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ आधारशक्त्यै नमः। ॐ मूलप्रकृत्यै नमः। ॐ आदिकूर्माय नमः। ॐ अनन्ताय नमः। ॐ पृथिव्यै नमः। ॐ धर्माय नमः। ॐ ज्ञानाय नमः। ॐ वैराग्याय नमः। ॐ ऐश्वर्याय नमः। ॐ धर्माय नमः। ॐ अज्ञानाय नमः। ॐ अवैराग्याय नमः। ॐ अनैश्वर्याय नमः। ॐ सूर्यमण्डलाय नमः। ॐ सोममण्डलाय नमः। ॐ ब्रह्मण्यमण्डलाय नमः। श्री मध्ये उमामहेश्वराभ्यां नमः। ಪೀಠಪೂಜಾಂ ಸಮರ್ಪಯಾಮಿ. ಈಗ ಕಲಶದಲ್ಲಿ ಉಮಾಮಹೇಶ್ವರರನ್ನು ಆವಾಹನೆ ಮಾಡಲಿಕೊಂಡು ಒಂದು ಕಲಶದಲ್ಲಿ ಉಮೆಯನ್ನು, ಇನ್ನೊಂದು ಕಲಶದಲ್ಲಿ ಮಹೇಶ್ವರನನ್ನು ಆವಾಹನೆ ಮಾಡಲಿಕೊಂಡು ಶಿವನ ಎಡಭಾಗದಲ್ಲಿ ಪಾರ್ವತಿ ಇರುವಂಥದ್ದು. ಆ ಕಡೆ ಇದ್ದು ಶಿವನ ಆವಾಹನೆ ಮಾಡುವಂತಹ ಕಲಶ, ಈ ಕಡೆ ಇದ್ದು ಪಾರ್ವತಿಯನ್ನು ಆವಾಹನೆ ಮಾಡುವಂತಹ ಕಲಶ. अभी दोनों कलश के बीच में उमामेश्वर जी के आवाहन कर रहे हैं। अभी हाथ जोड़कर प्रार्थना कीजिए। ओम कौशेयवसनां हेमाभां कमलासनां भक्तानां वरदा नित्यं पार्वती चिन्तयाम्यहम्। बिभ्रद्दार्भिः मृगमभयवरो सुप्रसन्नो महेशः सर्वालङ्कारदीप्तः सरजरो व्याघ्रचर्मात्तवासाः। ध्येया मुक्तापरागामृतरसगलिताद्रिप्रभः पञ्चवक्त्रः त्रक्षः कोटीरकोटि घटिततुहिनरोज्कलातुङ्गमौलिः।